अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। अन्तरिक्षे ऐतिहासिकीं यात्रां समाचर्य भारतं प्रत्यावर्तितः शुभांशु शुक्लः। दिल्ली विमानपत्तनस्थले केन्द्रीयमन्त्री जितेन्द्र सिंहः, दिल्ल्याः मुख्यमन्त्री रेखा गुप्ता अथ छात्राः शुभांशु शुक्लस्य भव्यं स्वागतं कृतवन्तः। प्रधानमन्त्री नरेन्द्र मोदी अद्य 11,000 कोटि मुद्रायाः प्रमुखं राष्ट्रिय राजमार्ग परियोजनाद्वयम् उद्घाटयेत्। परियोजनायां द्वारका एक्सप्रेसवे इत्येतस्य दिल्ली खण्डमपि अस्ति समाविष्टम्। निर्वाचनायोगस्य वार्ताहरैः समं महत्वपूर्णा वार्ता अद्य। मतदानचौरकार्यस्य कथिताधिकारवक्तव्ये अथ बिहारराज्ये प्रवर्तमानायाः मतदानसूचेः गहनपुनरीक्षणप्रकरणस्य SIR इत्येतस्य मध्ये एषा वार्ता समाचरति। विदेशसचिवः विक्रम मिस्त्री इत्येषः अद्य प्रभृति नेपालदेशस्य द्विदिवसीयाम् आधिकारिकीं यात्रां करोति। अत्रान्तरे उभयोः देशयोः मध्ये द्विपक्षीय सहयोग समेधनम् उद्दिश्य मन्त्रणा समायोजयिष्यते। नेपाल देशस्य प्रधानमन्त्रिणः KP शर्मा ओली इत्येतस्य भारतयात्रायाः प्राक् समाचरति एषा यात्रा। ट्रम्प इत्येषः ज़ेलेन्स्की इत्येतं कथितवान्, पुतिन इत्येषः इच्छति यूक्रेन देशस्य अन्यानि अपि स्थलानि। यूक्रेन देशेन समं रूस देशस्य सन्धिपरा अभियाचना। तावत् श्वः वाशिंग्टन नगरे ज़ेलेन्स्की इत्येषः ट्रम्प इत्येतं मिलेत्। अन्ते तावत् श्रीकृष्ण जन्माष्टम्याः पावने अवसरे गतदिने देशविदेशेषु श्रद्धालूनाम् उत्साहः दृष्टिं गतः। मुम्बई स्थलं समेत्य अनेकेषु स्थानेषु कार्यक्रमाणां भव्यतया आयोजनम्। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य दिल्ल्याः रोहिणीस्थले 11,000 कोटि मुद्रा समन्वितं प्रमुखं राष्ट्रिय राजमार्ग परियोजनाद्वयम् उद्घाटयेत्। एतासु परियोजनासु द्वारका एक्सप्रेसवे इत्येतस्य दिल्ली खण्डम् अथ नगरविस्तार मार्गपरियोजनाः सम्मिलिताः सन्ति। तावत् दिल्ली खण्डाय निर्धारिता परियोजना एषा यशोभूमिक्षेत्राय दिल्ली मेट्रो रेलयान निगमस्य नीलपट्टिका मार्गाय नारङ्गवर्णीयाय पट्टिकायै च सुविधाः प्रदद्यात्। अत्रावधौ प्रधानमन्त्री नरेन्द्र मोदी नगरविस्तारमार्गस्य द्वितीयखण्डस्य अन्तर्गतं दिल्ल्याः अलीपुर स्थलस्य दिघांव कला पर्यन्तं मार्गम् उद्घाटयेत् इति। भारतीयः अन्तरिक्षयात्री शुभांशु शुक्लः ऐतिहासिकस्य अन्ताराष्ट्रियान्तरिक्षस्थात्रस्य यात्रायाः अनन्तरं गतदिने भारतं प्रत्यावर्तितः। अत्रान्तरे दिल्ली विमानपत्तनस्थले केन्द्रीयमन्त्री जितेन्द्र सिंहः, दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता अथ इसरो इत्येतस्य भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य अध्यक्षः V नारायण इत्येषः, छात्राः च शुभांशु शुक्लस्य स्वागतं कृतवन्तः। निर्वाचनायोगेन अद्य नेशनल मीडिया सेंटर इत्याख्ये केन्द्रे पत्रकारसम्मेलनं समाहूतमस्ति। तावत् निर्वाचनायोगस्य वार्ताहरैः समम् अद्य महत्वपूर्णा वार्ता निर्धारिता अस्ति। मतदानचौरकार्यस्य कथिताधिकारवक्तव्ये अथ बिहारराज्ये प्रवर्तमानायाः मतदानसूचेः गहनपुनरीक्षणप्रकरणस्य SIR इत्येतस्य मध्ये एषा पत्रकारवार्ता समाचरति। कांग्रेस दलस्य पूर्वाध्यक्षः अथ लोकसभायां विपक्षनेता राहुल गान्धिः अद्य प्रभृति बिहारराज्ये मतदानाधिकारयात्रां समारभते। बिहारराज्यस्य 20तः अपि अधिकेषु जनपदेषु 1300 किलोमीटर मिता सुदीर्घा एषा भव्या मतदानाधिकारयात्रा सासाराम स्थलात् बियाडा प्राङ्गणतः प्रारभते। तावत् राहुल गान्धिः सायं 7 वादने तत्र औरंगाबाद स्थलस्य रमेश चौक क्षेत्रे एकां जनसभामपि सम्बोधयेत्।
एतस्यां यात्रायां आरजेडी इत्येतस्य दलस्य वरिष्ठः नेता तेजस्वी यादवः अथ इंडी इत्येतस्य दलस्य अनेके नेतारः सम्मिलिताः भवेयुः। विदेश सचिवः विक्रम मिस्त्री इत्येषः अद्य प्रभृति नेपालदेशस्य द्विदिवसीयाम् आधिकारिकीं यात्रां करोति। मिस्त्री इत्येषः नेपालदेशस्य विदेशसचिवस्य अमृत बहादुर राय इत्येतस्य निमन्त्रणं स्वीकृत्य नेपालदेशं गच्छति। अत्रान्तरे उभयोः देशयोः मध्ये सचिवस्तरीया मन्त्रणा समायोजयिष्यते। अवधेयं यत् विदेशसचिवस्य एषा नेपालदेशस्य यात्रा नेपाल प्रधानमन्त्रिणः केपी शर्मा ओली इत्येतस्य सेप्टेम्बर् मासे आयोजयिष्यमाणायाः भारतयात्रायाः प्राक् जायमाना अस्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः अथ कोरिया गणराज्यस्य विदेशमन्त्री चो ह्युन् इत्यसौ गतदिने नवदिल्ल्याम् औपचारिकीं वार्तां समारब्धवन्तौ। इदम् उपवेशनं चो ह्युन् इत्येतस्य भारतप्रवासमध्ये भवति इति अवधानयोग्यम्। कोरिया गणराज्यस्य विदेशमन्त्रिणः पदभारग्रहणानन्तरम् आधिकारिकरूपेण इयं हि प्रथमा भारतयात्रा अस्ति। अत्र क्रमे उभौ नेतारौ वार्तावधौ पारम्परिकरूपेण राष्ट्रियदिवसावसरे वर्धापनानि अयच्छताम्। भारतस्य स्वतन्त्रतादिवससदृशः दक्षिणकोरियादेशस्य तत्र नाम कोरियाई गणतन्त्रस्यापि दिवसः ऑगस्ट मासस्य 15 दिनाङ्के आमान्यते। उभयोः देशयोः मध्ये सेमीकण्डक्टर ग्रीन हाइड्रोजन इत्येतेषु क्षेत्रेषु विचारविमर्शस्य संभावना दृश्यते। समायोक्ष्यमाणायां वार्तायाम् आर्थिक प्रौद्योगिक रणनीतिक विषयेषु अपि चर्चा संभाव्यते इति। A day after your national day and our national day, I think is something again says a lot really about the value we attach to the relationship. Let me also take the opportunity to extend our greetings to you for the National Liberation Day of Korea. And your visit, I think, in many ways comes at a very important time. It's the 10th anniversary of our special strategic partnership. गतदिने देशे विदेशेषु च श्रीकृष्ण जन्माष्टमी महोत्सवः सश्रद्धं सोल्लासं च समाचरितं गतः। मन्दिराणि भव्यतया सज्जितानि आसन्। अत्रावसरे वृद्धाः भवन्तु प्रौढाः वा युवानः भवन्तु बालाः वा सर्वे एव श्रीकृष्णभक्ताः श्रीकृष्णं समाराधयितुम् आस्थाभावभरिताः दृष्टिं गताः। तावत् मथुरा वृन्दावनस्थलयोः देशस्य विभिन्नभागतः श्रद्धालवः सम्प्राप्तवन्तः। तत्रैव महाराष्ट्रस्य राजधान्यां मुम्बईनगर्यामपि पारम्परिकोत्साहपुरस्सरं जन्माष्टमी महोत्सवस्य उत्साहः अवलोकितं गतः। राजधान्यां दिल्ल्यां तावत् श्रद्धालवः मन्दिरं सम्प्राप्य श्रीकृष्ण जन्म महोत्सवे सश्रद्धं सहभागितां कृतवन्तः। तत्रैव जयपुर नोएडा अहमदाबाद स्थलेषु अपि श्रीकृष्ण जन्माष्टमी महोत्सवम् उपलक्ष्य श्रीकृष्ण भक्ताः उत्साहिताः आसन्। श्रीकृष्ण जन्मोत्सवम् उपलक्ष्य विभिन्नेषु स्थानेषु विविधाः कार्यक्रमाः अपि समायोजितं गताः। अत्र क्रमे लखनऊ स्थितस्य जयपुरिया विद्यालयस्य लघु लघु छात्रैः संस्कृतभाषायां मनोहारिणीं श्रीकृष्ण जन्म सम्बद्धा एका लघुनाटिका प्रदर्शिता। एतस्याः नाटिकायाः अंशम् इह अवलोकयन्तु।
कन्यायाज्ञाः अष्टम गर्भे पुत्रस्य जन्मं भविष्यति या कंसं हन्ता भविष्यति। कुत्रास्ति नवजात शिशु कन्या। हे दुष्टकंसः, तव नाशः निश्चितः एव कृष्णेनैव भविष्यति। यः गोकुले अस्ति, त्वं यत्र कुत्रापि गच्छतु, तव मरणं तु निश्चितः एव। मम नाशः मम मदनम्। अरे दुष्टकंसः, ईशा न जानाति, कृष्णः तु सर्वत्र अस्ति। आन्तरिकदृष्ट्या पश्यामश्चेत् तं द्रष्टुं शक्नुमः। पश्यन्तु, भगवान् विष्णुः कृष्णावतारी। प्रियाः वीक्षकाः, संस्कृतसंवलितस्य साप्ताहिकस्य वार्तावलीत्येतस्य कार्यक्रमस्य पुनः प्रसारणं भवन्तः अद्य प्रातः 7:30 द्रष्टुं शक्नुवन्ति। पश्यन्तु तावत् प्रचारचलचित्रं हि एतत्। राष्ट्रगोपः पुरोहितः लोके जनस्य यथा जीवनं भवति तद्वत् भाषायाः अपि किमपि जीवनं भवति। तज्जीवनकाले वागेव कञ्चन पन्थानम् अन्विष्यति। शस्यश्यामलां मातरं वन्दे मातरम्। एतद्धिवार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।